श्री गुरुभ्यो नमः। प्रथमोऽध्यायं प्रारम्भः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् अर्ग्वेदस्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथमचरित्र जपे विनियोगः ध्यानम्। ओम खड्गम चक्रगदेषु चापपदिघाञ्छूलं भुशुण्डीं शिरः शङ्खं संदधतीं करैस्त्रिनयनां सर्वाङ्ग भूषावृताम् नीलास्मच्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते करौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिसूर्यतनयो यो मनुः कथ्यते स्तमः निशामय तदुत्पत्तिम् विस्तरा ददतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेऽन्तरे पूर्वम् चैत्रवंश समुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यगु प्रजाः पुत्रा निभूरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवतु युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपो भवतु आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन कृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनम् वनम् स तत्रास्त्रमदद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालम् च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सोऽचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्त्वैः पालितम् पूर्वम् मया हीनम् पुरम् हिततु मद्भृत्यैस्तैरसद्भृत्तैः धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ती सदा मदः मम वैरिवशम् जातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिम् ध्रुवन्तेत्य कुर्वन्त्यन्यमहीभृताम् असम्यग्वयशीलैस्तैः कुर्वद्भिः सततम् यजम् सञ्चितः सोऽति दुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाख्यासे वैश्यमेकम् ददर्शसः स पृष्टस्ते न कस्तम् भो हेतुश्चागमनेऽत्र कः स शोक इव कस्मात्तम् दुर्मना इव लक्ष्यसे इत्याकर्ण्य वचस्तस्य भूपते प्रणयोदितम् प्रत्युवाच शतम् वैश्यः प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनाङ्कुले पुत्रदारैर्निरस्तश्च धनलो खादसाधुभिः
विहीनस्य धनैर्दारैः पुत्रैर्दाराजमेधनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहम् न वेद्मि पुत्राणाम् कुशला कुशलात्मिकाम् प्रवृत्तिम् स्वजनानाम् च दाराणाम् चात्र संस्थितः किम् नु तेषाम् गृहे क्षेममक्षेमम् किम् नु साम्प्रतम् कथम् ते किम् नु सद्वृत्ताम् दुर्वृत्ताः किम् नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किम् भवतः स्नेहमनुबद्धादिमानसम् वैश्यौवाच एवमेतद्यथा प्राह भवानस्मद्गतम् वचः किम् करोमि न बध्नाति मम विष्णुरताम् मनः यैः सञ्चिच्य पितृस्नेहम् धनलुब्धैर्निराकृतः पतिस्वजनहार्थम् चाहार्थिते स्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणम् चित्तम् विगुणेष्वपि बन्धुषु तेषाम् कृते मे निःश्वासो दौर्मनश्च जायते करोमि किम् यन्नमस्तेष्व प्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रम् तम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा ततौ यथा न्यायम् यथार्हम् तेन संविदम् उपविष्टौ कथाः काश्चिदु चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवंस्तामहम् प्रष्टुम् इच्छाम्येकम् वदस्व तद् दुःखाय जन्मे मनः स्वचित्ताय तताम् विना मम त्वम् गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयम् च निवृतः पुत्रैर्दारैर्भृत्यैस्तथोऽङ्गितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहम् च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषमे मम त्वाकृष्टमानसौ तत्किमेतन्महाभागा यन्मोहो ज्ञानिनोरपि ममाश्च च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागा याति चैवम् पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रामन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिवस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यम् किन्तु ते न हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानम् च तन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम् मनुष्याणाम् च यत्तेषाम् तुल्यमन्यस्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गांश्चावचक्षुषु कणमोक्षारुदान्मोहात्पीच्यमानावपिक्षुधा मानुषामनुजव्याघ्र साभिलाषास्तुतान् प्रति लोभात् प्रत्युपकाराजान्वेतान् किम् न पश्यसि तथापि ममतावर्त्ते व्योहगर्त्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगतु ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्टमोघाय महामाया प्रयच्छति तया विसृज्यते विष्णुम् जगते तच्चराचरम् सैषा प्रसन्ना वरदानुणाम् भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवान्
ब्रवीति कथमुत्पन्ना सा कर्मास्यास्ति किं द्विज यत् प्रभावा च सा देवी यत् स्वरूपा यदुद्भवा तत्सर्वं स्तोति विच्छामि त्वत्तो ब्रह्मविदां वर। ऋषि उवाच नित्यैव सा गतं मूर्तिस्तया सर्वविदं ततं तथापि तत्समुत्पत्तिः बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुजगत्येकार्णवीकृते आस्तीर्यशेषमभजत्कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तापसुरौ चोग्रौ प्रस्तुतं च जनार्दनं दुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिणेत्रकृतालयां विश्वेस्तरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभुः। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वशत्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्याजानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विशिष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृति रूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्थं च सर्वश्च गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोध लक्षण लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण भुषण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्पति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सरसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यजा त्वजा जगत्स्रष्टा जगत्पात्यत्यो जगतु स्तोपि निद्रावशमुनीतः कस्त्वां स्तोतिमिहेश्वरः विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैस्त्वैरुदारैर्देवि संस्तुता मोहजितौ दुराधर्शा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियता भच्युतो लघु बोधश्च क्रियतामश्च हन्तुमेतौ महासुरौ। ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्राश्च नासिका बाहुः हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेहिसेनात् ततः सदृशे च तौ मधुकैटभौ दुरात्मानावधि वीर्यपराक्रमौ क्रोधरक्ते क्षणावक्तुं ब्रह्माणौ जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान्
हरिः पञ्चवर्षसहस्राणि बाहु प्रहरणो विभुः तावप्यदिवरोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोस्त्वत्तो व्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे दुष्टौ मम वज्जावुभावपि किमन्येन वरेणात्र एतावद्धि व्रतम् मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापो मयम् जगत् विलोक्यताभ्याङ्गरितो भगवान् कमले क्षणः आवां जहि न यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्नी जघनी शिरसीतयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयम् प्रभावमस्या वेद्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभ वधो नाम प्रथमोऽध्यायः।